श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 84तमः सर्गः। राममाश्वासयानेतु लक्ष्मणे भ्रातृवत्सले निक्षिप्य गुल्मान् स्वस्थाने तत्रागच्छत् विभीषणः। नानाप्रहरणैर्वीरैः चतुर्भिः सचिवैर्वृतः नीलाञ्जनचयाकारैः मातङ्गैरिव यूथपः। सोऽभिगम्य महात्मानं राघवं शोकलालसं वानरांश्चैव ददृशे बाष्पपर्याकुले क्षणान्। राघवं च महात्मानं इक्ष्वाकुकुलनन्दनं ददर्श मोहमापन्नं लक्ष्मणस्याङ्कमाश्रितम्। व्रीळितं शोकसन्तप्तं दृष्ट्वा रामं विभीषणः अन्तर्दुःखेन दीनात्मा किमेतदिति सोऽब्रवीत्। विभीषणमुखं दृष्ट्वा सुग्रीवं तांश्च वानरान् लक्ष्मणोवाच मन्दार्थम् इदं बाष्पपरिप्लुतः। हतामिन्द्रजिता सीताम् इह श्रुत्वैव राघवः हनुमद्वचनात् सौम्य ततो मोहमुपागतः। कथयन्तं तु सौमित्रिं संनिवार्य विभीषणः पुष्कलार्थमिदं वाक्यं विसङ्गं राममब्रवीत्। मनुजेन्द्रार्तरूपेण यदुक्तं च हनुमता तदयुक्तमहं मन्ये सागरस्येव शोषणम्। अभिप्रायन्तु जानामि रावणस्य दुरात्मनः सीतां प्रति महाबाहो न च घातं करिष्यति। याच्यमानस्तु बहुशः मया हितचिकीर्षुणा वैदेहीम् उत्सृजस्वेति न च तत्कृतवान् वचः। नैव साम्नानदानेन न भेदेन कुतो युधा सा द्रष्टुमपि शक्येत नैव चान्येन केनचित्। मायामयीं महाबाहो तां विद्धि जनकात्मजां वानरान् मोहयित्वा तु प्रतियातः स राक्षसः। चैत्यं निकुम्भिलां नाम यत्र होमं करिष्यति हुतवान् उपयातो हि देवैरपि सवासवैः दुराधर्षो भवत्येव सङ्ग्रामे रावणात्मजः। तेन मोहयता नूनम् एषा माया प्रयोजिता विघ्नम् अन्विच्छता तत्र वानराणां पराक्रमे। ससैन्यास्तत्र गच्छामः यावत् तन्न समाप्यते त्यजेमं नरशार्दूल मिथ्या सन्तापमागतम्। सीदते हि बलं सर्वं दृष्ट्वा त्वां शोककर्षितम् इह त्वं स्वस्थहृदयः तिष्ठ सत्त्वसमुच्छ्रितः लक्ष्मणं प्रेषयास्माभिः सह सैन्यानुकर्षिभिः।
एष तं नरशार्दूलः रावणिं निशितैः शरैः त्याजयिष्यति तत्कर्म ततो वध्यो भविष्यति। तस्यैते निशितास्तीक्ष्णाः पत्रिपत्राङ्गवाजिनः पतत्रिणैवा सौम्याः शराः पास्यन्ति शोणितम्। तं सन्दिश महाबाहो लक्ष्मणं शुभलक्षणं राक्षसस्य विनाशाय वज्रं वज्रधरो यथा। मनुजवर न कालविप्रकर्षः रिपुनिधनं प्रति यत् क्षमोऽद्य कर्तुं त्वमतिसृज रिपोर्वधाय वाणीम् अमररिपोर्मथने यथा महेन्द्रः। समाप्तकर्मा हि स राक्षसाधिपः भवत्यदृश्यः समरे सुरासुरैः युयुत्सता तेन समाप्तकर्मणा भवेत् सुराणामपि संशयो महान्। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 84तमः सर्गः।